श्रीकल्याणमन्दिरस्तोत्रम्। कल्याणमन्दिरमुदारमवद्यभेदि भीताभयप्रदमनिन्दितमङ्घ्रिपद्मं संसारसागरनिमज्जदशेषजन्तु पोतायमानमभिनम्य जिनेश्वरस्य। यस्य स्वयं सुरगुरुर्गरिमाम्बुराशे स्तोत्रं सुविस्तृतमतिर्न विभुर्विधातुं। तीर्थेश्वरस्य कमठस्मय धूमकेतोस्तस्याहमेष किल संस्तवनं करिष्ये। सामान्यतोऽपि तौ वर्णयितुं स्वरूपमस्मादृशः कथमधीश भवन्त्यधीशाः। दृष्टोऽपि कौशिकशिशुर्यदि वा दिवान्धो रूपं प्ररूपयति किं किल घर्मरश्मेः। मोहक्षयादनुभवन्नपि नाथमर्त्यो नूनं गुणान् गणयितुं न तव क्षमेत। कल्पान्तवान्तपयसः प्रकटोऽपि यस्मान् मीयेत केन जलधिर्ननु रत्नराशिः। अभ्युद्यतोऽस्मि तव नाथ जडाशयोऽपि कर्तुं स्तवं लसदसङ्ख्यगुणाकरस्य। बालोऽपि किं न निजबाहुयुगं वितत्य विस्तीर्णतां कथयति स्वधियाम्बुराशे। ये योगिनामपि न यान्ति गुणास्तवेश वक्तुं कथं भवति तेषु ममावकाशः। जाता तदेवमसमीक्षितकारितेयं जल्पन्ति वा निजगिरा ननु पक्षिणोऽपि। आस्तामचिन्त्य महिमा जिनसंस्तवस्ते नामापि पाति भवतो भवतो जगन्ति। तीव्रतपोपहत पान्थजनान्निदाघे प्रीणाति पद्मसरसः सरसो निलोऽपि। हृद्वर्तिनि त्वयि विभो शिथिली भवन्ति जन्तुः क्षणेन निविडा अपि कर्मबन्धा। सद्यो भुजङ्गममया इव मध्यभागमभ्यागते वनशिखण्डिनि चन्दनस्य। मुच्यन्ते एव मनुजः सहसा जिनेन्द्र रौद्रैरुपद्रवशतैस्त्वयि वीक्षितेऽपि। गोस्वामिनि स्फुरत तेजसि दृष्टमात्रे चौरैरिवाशु पशवः प्रपलायमानैः। त्वं तारकोजिन कथं भविनां त एव त्वामुद्वहन्ति हृदयेन यदुत्तरन्तः। यद्वाधृतस्तरति यज्जलमेष नून मन्तर्गतस्य मरुतः सकलानुभावः। यस्मिन् हरप्रभृतयोऽपि हतप्रभावः सोऽपि त्वया रतिपतिः क्षपिता क्षणेन। विद्यापिता हुतभुजः पयसाथेन पीतं न किं तदपि दुर्धरवाडवेन। स्वामिन्ननल्पगरिमाणमपि प्रपन्नास्त्वां जन्तवः कथमहो हृदये दधानाः। जन्मोदधिं लघुतरन्त्यतिलाघवेन चिन्त्यो न हन्त महतां यदि वा प्रभावः। क्रोधस्त्वया यदि विभो प्रथमं निरस्तो ध्वस्तास्तदा वद कथं किल कर्म चौराः। प्लोषत्यमुत्र यदि वा शिशिरापि लोके नीलद्रुमाणि विपनानि न किं हिमानि। त्वां योगिनो जिन सदा परमात्मरूप मन्वेषयन्ति हृदयाम्बुजकोशदेशे। पूतस्य निर्मलरुचेर्यदि वा किमन्य दक्षस्य सम्भवपदं ननु कर्णिकायाः। ध्यानाज्जिनेश भवतो भविनः क्षणेन देहं विहाय परमात्मदशां व्रजन्ति। तीव्रानलादुपलभावमपास्य लोके चामीकरत्वमचिरादिव धातुभेदाः। अन्तः सदैव जिनयस्य विभाव्यसे त्वं भव्य हि कथं तदपि नाशयसे शरीरम्। एतत्स्वरूपमथ मध्यविवर्तिनो हि यद्विग्रहं प्रशमयन्ति महानुभावाः। आत्मा मनीषिभिरयं त्वदभेदबुद्ध्या ध्यातो जिनेन्द्र भवतीह भवत्प्रभावः। पानीयमप्यमृतमित्यनुचिन्त्यमानं किन्नाम नो विषविकारमपाकरोति। त्वामेव वीततमसं परवादिनोऽपि नूनं विभो हरिहरादिधिया प्रपन्नाः। किं काचिकामिलिभिरीशितोऽपि शङ्खो नो गृह्यते विविधवर्णविपर्ययेण। धर्मोपदेशसमये सविधानुभावा दास्तां जनो भवति ते तरुरप्यशोकः। अभ्युद्गते दिनपतौ समहीरुहोऽपि किं वा विबोधमुपयाति न जीवलोकः। चित्रं विभो कथमवाङ्मुखवृन्तमेव विश्वक्पतत्यविरलासुरपुष्पवृष्टिः। त्वद्गोचरे सुमनसां यदि वा मुनीश गच्छन्ति नूनमध एव हि बन्धनानि। स्थाने गभीरहृदयोदधि सम्भवायाः पीयूषतां तव गिरः समुदीरयन्ति। पीत्वा यतः परमसम्मदसङ्गभाजो भव्याव्रजन्ति तरसाप्यजरामरत्वं। स्वामिन् सुदूरमौनम्य समुत्पतन्तो मन्ये वदन्ति शुचयः सुरचामरौघाः। एस्मै नतिं विदधते मुनिपुङ्गवाय ते नूनमूर्धगतयः खलु शुद्धभावाः। श्यामं गभीरगिरिमुज्ज्वलहेमरत्न सिंहासनस्थमेव भव्यशिखण्डिनस्त्वाम् आलोकयन्ति रभसेन नदन्तमुच्चैश्चामीकरादृशिरसीव नवाम्बुवाहम्। उद्गच्छता तौषितिद्युतिमण्डलेन लुप्तच्छदच्छ वीरशोकतरुर्बभूव। सान्निध्यतोऽपि यदि वा तौ वीतराग नीरागतां व्रजति को न सचेतनोऽपि। भो भोः प्रमादमवधूय भजध्वमेन मागत्य निर्वृतिपुरीं प्रति सार्थवाहम्। एतन्निवेदयति देव जगत्त्रयाय मन्ये नदन्नभिनभः सुरदुन्दुभिस्ते। उद्योतितेषु भवता भुवनेषु नाथ तारान्वितो विधुरयं विहिताधिकारः। मुक्ताकलापकलितोल्लसितात् पत्रव्याजात्रधा धृततनुर्ध्रुवमभ्युपेतः। स्वेन प्रपूरत जगत्त्रयपिण्डितेन कान्तिप्रतापयशसामिव सञ्चयेन। माणिक्यहेमरजतप्रविनिर्मितेन सालत्रयेण भगवन्नभितो विभासि। दिव्यस्रजोजिनमत्रिदशाधिपानामुत्सृज्य रत्नरचितानपि मौलिबन्धान्। पादौ श्रयन्ति भवतो यदि वा परत्र त्वत्सङ्गमे सुमनसो न रमन्त एव। त्वं नाथ जन्मजलधेर्विपरान्मुखोऽपि यत्तारयस्य सुमतो निजपृष्ठलग्नान्। युक्तं हि पार्थिव नृपस्य सतस्तवैव चित्रं विभो यदसि कर्म विपाकशून्यः। विश्वेश्वरोऽपि जनपालकदुर्गतस्त्वं किं वाक्षरप्रकृतिरप्यलिपिस्त्वमीश। अज्ञानवत्यपि सदैव कथञ्चिदेव ज्ञानं त्वयि स्फुरति विश्वविकासहेतुः। प्राग्भारसम्भृतनभांसि रजांसि रोषा दुत्थापितानि कमिठेन शठेन यानि। छायापितैस्तौ न नाथ हता हताशो ग्रस्तस्त्वमीभिरयमेव परं दुरात्मा। यद्गर्जदूर्जितघनौघमदभ्रभीम भ्रश्यत्तडिन्मुसलमांसलघोरधारं। दैत्येन मुक्तमथ दुस्तरवारिदध्रे तेनैव तस्य जिनदुस्तरवारिकृत्यम्। ध्वस्तूर्ध्वकेशविकृताकृतिमर्त्यमुण्डप्रालम्बभृद्भयद्वक्त्र विनिर्यदग्निः। प्रेतव्रजः प्रतिभवन्तमपीरितो यः सोऽस्याभवत्प्रतिभवं भवदुःखहेतुः। धन्यास्त एव भुवनाधिपये त्रिसन्ध्य माराधयन्ति विधिवद्विधुतान्यकृत्याः। भक्त्योल्लसत्पुलकपक्ष्मलदेहदेशा पादद्वयं तौ विभो भुवि जन्मभाजः। अस्मिन्नपारभववारिनिधौ मुनीश मन्ये न मे श्रवणगोचरतां गतोऽसि। आकर्णिते तु तौ गोत्रपवित्रमन्त्रे किं वा विपद्विषधरी सविधं समेति। जन्मान्तरेऽपि तौ पादयुगं न देव मन्ये मया महितमीहितदानदक्षं। तेनेह जन्मनि मुनीश पराभवानां जातो निकेतनमहं मथिताशयानां। नूनं न मोहतिमिरावृतलोचनेन पूर्वं विभो सकृदपि प्रविलोकितोऽसि। मर्माविधो विदुरयन्ति हि मामनर्था प्रोद्यत्प्रबन्धगतया कथमन्यथैते। आकर्णितोऽपि महितोऽपि निरीक्षितोऽपि नूनं न चेतसि मया विधृतोऽसि भक्त्या। जातोऽस्मि तेन जनबान्धव दुःखपात्रं यस्मात् क्रियाः प्रतिफलन्ति न भावशून्याः। त्वं नाथ दुःखिजनवत्सल हे शरण्य कारुण्यपुण्यवसते वशिनां वरेण्य। भक्त्या न ते मयि महेश दयां विधाय दुःखाङ्कुरोद्दलन तत्परतां विधेहि। निःशङ्ख्यसार शरणं शरणं शरण्य मा साध्य साधति रिपुप्रथितावदानं। त्वत्पादपङ्कजमपि प्रणिधानवन्ध्यो वन्ध्योऽस्मि चेद्भुवनपावनहाहतोऽस्मि। देवेन्द्रवन्द्यविदिताखिलवस्तुसार संसारतारक विभो भुवनाधिनाथ। त्रायस्वदेव करुणाहृदि मां पुनीः सीदन्तमद्यभयदव्यसनाम्बुराशे। यद्यस्ति नाथ भवदङ्घ्रिसरोरुहाणां भक्तेः फलं किमपि सन्ततसञ्चितायाः। तन्मे त्वदेकशरणस्य शरण्यभूयाः स्वामी त्वमेव भुवनेत्र भवान्तरेऽपि। इत्थं समाहितधियो विधिवज्जिनेन्द्र सान्द्रोल्लसत्पुलककञ्चुकिताङ्गभागा। त्वद्बिम्बनिर्मलमुखाम्बुजबद्धलक्षा एषस्तवं तव विभो रचयन्ति भव्याः। जननयनकुमुदचन्द्रप्रभास्वराः स्वर्गसम्पदो भुक्त्वा ते विगलितमलिनिचया अचिरान्मोक्षं प्रपद्यन्ते।